भगवते वासुदेवाय। चतुर्थस्कन्धः अथ नवमोऽध्यायः। मैत्रेय उवाच त एवम् उत्सनभया उरुक्रमे कृदावनामा प्रययुस्त्रिविष्टभम् सहस्रशीर्षाभितदो गुरुत्मदा मधोर्वनं वृत्य दिदृक्षया गदः स वै धिया योगविपाकतीव्रया हृत्पद्मकोशे स्फुरितं तडित्प्रभम् तिरोहितं सकसैवोपलक्ष्य बहिस्थितं तव वस्तं तदर्शनेनागदसाध्वसक्षिदाव वन्ददाङ्गं विनमय्य दण्डवद् भृग्भ्यां प्रपश्यन् प्रबिभन्निवार्भगः चुम्बन्निवास्येन भुजैरिवाश्लिशन् सदं दिवक्षन्दमदद्विदं हरिर्ज्ञात्वा सौ सर्वस्य च हृद्यवस्थितः कृताञ्जलिं ब्रह्ममयेन कम्बुना सपस्पर्शबालं कृपया कपोले स वै तदैव प्रतिपादितां गिरं दैवीं परिज्ञातपरात्मनिर्णयः तं भक्तिभावो अभ्यगृणाद सत्वरं परिश्रुतोरुश्रवसं ध्रुवक्षितिः ध्रुव उवाच य अन्धप्रविश्य मम वाजिवां प्रसुप्तां सञ्जीवयत्यखिल शक्तिधरस्वधाम्नाम् अन्यंश्च हस्तचरणश्रवणत्वगादीन् प्राणानमो भगवते पुरुषाय तुभ्यम् एकस्त्वमेव भगवन्निदमात्मशक्त्या मायाख्ययोरुगुणया महदाद्यदेशेशं सृष्टानुविश्य पुरुषस्तदसद्गुणेषु नानेव दारुषु विभावसु वद्विभासि त्वद्दत्तया वयुनयेदमचष्ट विश्वं सुप्तप्रबुद्ध इव नादभवत्प्रपन्नः तस्यापवर्ग्यक्षरणं तव पादमूलं विस्मर्यते कृतविदा कथमार्थबन्धो नूनं विमुष्टमदयस्तव मायया ते ये त्वां भवाप्यय विमोक्षणमन्यहेतोः अर्चन्ति कल्पतरुं गुणपोपभोग्य इच्छन्ति यल्स्पर्शजनं निरदयम अपि नृणां या निवृत्तिस्तनुभूतां तव पादपद्म ध्यानात् भवज्जनकदा श्रवणेन वा स्यात् सा ब्रह्मणि स्वमिह मन्यभिनादमाभूत् किं त्वन्दकासि लुलितात् पततां विमानात् भक्तिं मुकुप्रवहतां त्वयि मे प्रसङ्गो भूयादनन्दमकदाममलाशयानां येनाञ्जसोल्बणमुरुवस्व्यसनं बबाब्धे नेशे भवद्गुणकदामृतपानमत्तः तेन स्मरन्त्यतितरां प्रियमीशमर्त्यं ये चान्वदसुदसुहृद्गृहवित्तदाराः ये त्वद्भजनावदभयदीप पदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः तिर्यङ्गद्विजसरसि पददेव दैत्यम् अर्त्यादिभिपरिचितं सदसद्विवेशम् रूपं स्तविष्टमजते महदाद्यनेकं नादः परं परमवेद्मि न यत्र वादः कल्पान्त एतदखिलं जठरेण गृह्णन् शेदे पुमान् स्वदृगनन्दसकस्तदङ्गे यन्नाभिसिन्धुरुककाञ्चनलोकपद्म गर्भेद्युमान् भगवते प्रणत अस्मि तस्मै त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवास्त्रधीशः यद्बुद्ध्यवस्थितिमण्डकिलदसुदृश्य द्रष्टास्तिदावमधिमखो व्यतिरिक्त आस्ते यस्मिन् विरुद्धगदयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवग्मेकनन्दमाद्य आनन्दमात्रमिकारमहं प्रपद्ये सत्याशिषो हि भगवत्स्तव पादपद्मम् आशीस्तानुभजद पुरुषार्थमूर्तेः अप्येवमार्य भगवान् परिपादि दीनान् वाश्रेम वत्सकमनुग्रहकादर अस्मान् मैत्रेय उवाच अधाविष्टुद एवं वै सत्सङ्कल्पेन धीमदां भृत्यानुरक्तो भगवान् प्रतिनन्द्येदमब्रवीत् श्रीभगवानुवाच वेदाहं ते व्यवसितं हृदि राजन्यबालग तत्प्रयच्छामि भद्रं ते दुरापममि सुव्रता
नान्येरधिष्ठितं भद्र यद्भ्राजिष्णु ध्रुवक्षिति यत्र ग्रहर्क्षताराणां ज्योतिषां चक्रमाहितं मेढ्यां रो चक्रवत्स्थास्नु परस्तात् कल्पवासिनां धर्म अग्निः कश्यपः शुक्रो मुनयो ये वनौकसखां चरन्ति दक्षिणीकृत्य भ्रमन्दो यत्सतारकाकां प्रस्थिते तु वनं पित्रा दत्त्वा गां धर्मसंश्रयकां षष्टित्रिशद्वर्षसाहस्रं रेक्षिता व्याहतेन्द्रियकां त्वद्भ्रातर्युत्तमे नष्टे मृगयायां तु तन्मनाकाम् अन्वेषन्ति वनं मादा दावाग्निं सा प्रवेश्यति इष्टा मां यज्ञहृदयं यज्ञैः पुष्कलदक्षिणैः भुक्त्वा चेहाशिषः सत्या अन्ते मां सस्मरिष्यसि ततो गन्धासि मत्स्थानं सर्वलोका नमस्कृतम् उपरिष्टादृशिभ्यस्तं यतो नावर्तते गतः मैत्रेय उवाच इत्यर्चित स भगवान् अदिदिश्यात्मनः पदं बालस्य पश्यतो धाम स्वमग्गात् गरुडध्वजः स अपि सङ्कल्पजं विष्णो पादसेवापसादितं प्राप्य सङ्कल्पनिर्वाणं नादिप्रीद अभ्यगात् पुरं विदुर उवाच सुदुर्लभं यत्परमं पदं हरेर्मायाविनस्तच्चरणार्जनार्जितं लब्ध्वाप्यसिद्धार्थमिवैकजन्मना कथं स्वमात्मानममन्यदार्थविद् मैत्रेय उवाच माधुसपत्न्या वाग्बाणैर्हृदि विधस्तु तान् स्मरन् नैचन्मुक्तिपदेर्मुक्तिं तस्मत्तामपुपेयिवान् ध्रुव उवाच समाधिनानैकभवेन यत्पदं विदुसनन्दादय ऊर्ध्वरेत्सः मायसैहरकं षड्भिरमुष्य पादयोः छायामुपेत्यापगतः पृथक् मतिः अहो बदं ममानात्म्यं मन्दभाग्यस्य पश्यद भवच्छिदपादमूलं गत्वा अयाचेयन्ददवत् मदेर्विदूषिता देवैः पदद्भिरसहिष्णुभिः यो नारदवजस्तथ्यं नाग्राहिष्यमसत्तमः दैवी मायामुपाश्रित्य प्रसुप्त इव भिन्नभृक् तप्ये द्वितीय अप्यसति भाद्रभाद्रव्यहृद्रज्जु मय्यैत्पार्थदं व्यर्थं चिकित्सैव गदायुषी प्रसाद्य जगदात्मानं तपसा दुष्प्रसादनं भवच्छिदमया च अहं भवं भाग्यविवर्जितकां स्वाराज्यं यच्छदो मौढ्या आत्मनो मे भिक्षितो बद ईश्वराक्षीणपुण्येन फलीकारानिवादनः मैत्रेय उवाच न वै मुकुन्दस्य पदारविन्दयो रजोजुष्यस्तदा भवादृशा जनाः वाञ्छन्ति तदास्य मृद अर्थमानात्मनो यदृच्छया लब्धमनः समृद्धयः आकर्ण्यात्मजमायान्दं सवरेत्य यदा आगतं राजा न श्रद्धते भद्रम् अभद्रस्य कृतो मम श्रद्धाय वाक्यं देवर्षेर्हर्षवेगेन दर्शितः वार्ताहर्तुरधिप्रीतो हारं प्रदात्महादनं सदश्वं रथमारुह्य कार्तस्वरपरिष्कृतं ब्राह्मणैः कुलवृद्धैः च पर्यस्त अमात्यबन्धुभिः शङ्खदुन्दुभिनादेन ब्रह्मकोशेन वेणुभिः निश्चक्रमाक्रामपुरोतार्न आत्मजा भीषणोत्सुकः सुनीति सुरुचिस्यास्य महिष्यौ रुक्मभूषिते आरुह्य शिबिकां सार्धम् उत्तमेनाभिजग्मधुः तं पृष्ठोपवनाभ्रास आयान्दं तरसारथात् आवरुह्य नृपस्तूर्णम् आसाद्य प्रेम विह्वलः परिरेव अग्गजं दोर्भ्यां दीर्घोत्कण्ठमनाश्वसन् विक्ष्वक्सेनाङ्क्रिसंस्पर्श हदाशेक्षाकबन्धनम् अधा जिक्रन्मुहूर्ध्वग्नि शीतैर्नयनवारिभिः स्नापयामास तनयं जातोर्धाम मनोरथः अभिवन्द्य पितुपादा वाशीर्भिश्चाभिमन्त्रितः ननाम मातरौ शीर्ष्णा सत्कृतः सज्जनाग्रणीः सुरुचितं चित्सं समुत्थाप्य पादावनतमर्भगं परिष्वज्याह्य जीवेदि बाष्पगद्गदया गिरा
यस्य प्रसन्नो भगवान् गुणैर्मैत्रादिभिर्हरिः तस्मै नमन्ति भूतानि निम्नपाप इव स्वयम् उत्तमश्च ध्रुवश्चोभा व अन्योन्यं प्रेम विह्वलौ अङ्गसङ्गादुत्पुलगा वस्रौख्यं मुहुरुहदुः सुनीतिरस्य जननी प्राणेभ्य अभिप्रियं सुतम् उपगुह्य जनाबाधिं तदङ्गस्पर्शन निर्वृतां पयस्तनाभ्यां शुस्राव नेत्रज्जै सलिलै शिवैः तथाभिषिच्यमानाभ्यां वीरवीरस्सुवो मुहुः तां शशंसुर्जनाराज्ञीं दृष्ट्या ते पुत्र आर्तिः प्रतिलब्धश्चिरं नष्टो रक्षितामण्डलं भुवः अभ्यर्चितस्त्वया नूनं भगवान् प्रणदार्तिः यदनुध्यायिनो धीरा मृत्युं जिज्ञुः सुदर्जयम् लालिम्यानं जनैरेवं ध्रुवं सम्भ्रातरं नृपः आरोप्य करिणीं हृष्टा स्तूयमानो विशत्पुरं तत्र तत्रोपसंक्लुप्तैर्लसन्मकरतोरणैः संवृतैः कदलीस्तम्भैः पूगपोदैश्च तद्वितैः चूदपल्लववासस्रं मुक्तादाम विलम्बिनिः उपस्कृतं प्रतिद्वारम् अपां कुम्भैः सदीपकैः प्राकारैर्गोपुरागारैः शादकुम्भपरिच्छदैः सर्वदा अलङ्कृतं श्रीमद् विमानः शिखरद्युभिः मृष्टचत्वरथ्याट मार्गं चन्दनचर्चितं लाजाक्षतैः पुष्पफलैस्ता तण्डुलैर्बलिरिभ्युदम् ध्रुवाय पदिदृष्टाय तत्र तत्र पुरस्त्रियः सिद्धार्थाक्षदद्यम्भुर्दुर्वा पुष्पः फलानि च उपजगृप्रयुज्ञाना वात्सल्यादाशिषत्सतीः शृण्वंस्तद्वल्गुगीतानि प्राविशद्भवनं पितुः महामणिव्रातमये स तस्मिन् भवनोतमे लालितो नितरां पित्रा न्यवसद्दिविदेववद् पयःफेन दिभाषय्या दान्दारुक्मपरिच्छदाः आसनानि महार्हाणि यत्र रौक्मा उपस्कराः यत्र स्फटिककुड्येषु महामारगतेषु च मणिप्रदीपा आभान्ति ललनारत्नसंयुताः उद्यानानि च रम्याणि विचित्रैरमरुद्रमैः कूजद्विहङ्गमिथुनैः गायन्मत्तमधुव्रतैः वाप्यो वैडूर्यसोपानाः पद्मोल्पलकुमुद्वतीः हंसकारन्दवकूलैर्जुर्ष्टाचक्राः स्वरारसैः उत्तानपादो राजर्षिः प्रभावं तनयस्य तं श्रुत्वा दृष्ट्वाद्भुततमं प्रपेदे विस्मयं परं वीक्ष्योडवयसं तं च प्रकृतीनां च सम्मदम् अनुरक्तप्रजं राजा ध्रुवं चक्रे भुवपदिम् आत्मानं च प्रवयः स माकलय्यविशाम्पतिः वनं विरक्तप्रादिष्ट्वा विमृशत्स्नात्मनो गतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे ध्रुवराज्याभिषेकवर्णनं नाम नवम अध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।